यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च संतुष्टः तस्य कार्यं न विद्यते. यस्त्वात्म यस य पराघात आधा स उसको आधा त यस यस फिर आधा त यस्त यानी आगे आधा त को वा जोड़ा हुआ है. यस त्वा यस त्वा यस्त्वा यस्त्वात्म यस्त्वा आगे त्म यस्त्वात्म यस्त्वात्मरतिरेव स्यात् रतिरेव स्यात् रतिरेव स्यात् रेवस याद स्याद स्याद आधा स उसको याद. यस्त्वात्म यस त्वात्म रतिरेव यस त्वात्म यस त्वात्म रतिरेव तीरस्व रतिरेव आगे स्याद स्याद. बोलते समय यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च आत्मतृप्तश्च तृप् तृप् आधा प तश्च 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 आत्मतृप्तश्च आत्मतृप्तश्च मानवः आत्मन्येव च आत्मन् आत्मन् येव च य यज्ञ का ये आत्मन्येव च नहीं आत्मन्येव च नहीं बोलना. आत्मन येव आत्मन येव च पूरा आगे का च पूरा. आत्मन्येव च संतुष्टः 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 तस्य कार्यं न विद्यते. तस्य तस्य तस आधा स उसको य तस्य तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते. पूरा श्लोक. यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च संतुष्टः आत्मन्येव च संतुष्टः तस्य कार्यं न विद्यते.